नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः यात इषुः शिवतमा शिवम् बभूव ते धनुः शिवा शरव्या जातवत जानो रुद्रमृडजा या ते रुद्रशिवातनूरघोरापापकाशिनी तया नस्तनु वा यामिषुम् गिरिशन्त हस्तेऽपि भर्ष्यस्तवे शिवाङ्गिरित्रताम् कुरु वाहिकुम्सेः पुरुषम् जगत् शिवेन वचसात्त्वा यथा नः सर्वमि जगदजक्ष्मगुम् सुमना असत् अध्यवोचदधिभक्ता प्रथमो दैव्योऽभिषक् अहीगृश्च सर्वा आञ्जम् भजन् सर्वाश्च जातु धान्यः असौ यस्ताम्र अरुण उत बभ्रुः सुमङ्गलः ये जे मागुम् रुद्रा अभितो दिक्षुश्रिताः सहस्रशो बैठागुम् हेडई इमहे असंयोभसर्पति नीलग्रीवो विलोहितः उतैनम् गोपा अदृशन्नदृशन्नुदहार्यः उतैनम् विश्वाभूतानि स दृष्टो मृडजातिनः नमो अस्तु नीलग्रीवायसहस्राक्षायमीढुषे अथोजे अस्य सत्त्वा नो हन्तेभ्योऽ प्रमुञ्च धन्वनस्त्वमुभजोरार्त्तियोर्ज्याम् याश्च ते हस्तकिषवः परादाव